भजभयचराधं गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं रजनीकान्तं कमलनयनं योगविद्यानगाम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सौराक्षे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालं ओंकारममलेश्वरं करल्यां वैद्यनाथं च काकिन्यां भीमशङ्करं चैतुवन्दे पुराणेशं नागेशं नागतामरि वाराणस्यां तुलसीदेशं त्र्यम्बकं गामतीतटे हिमालये तु देवालयं वसमेशं च स्यालये एतानि ज्योतिर्लिङ्गानि सायं प्रातःपदे नर सातजन्मकृतं पापं स्मरणेन विनाश्यते। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। पापोऽहं पापकर्माः पापात्मा पापसम्भवः त्राहि मां पार्वती